ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಅಂಗಾರಕ ಸಂಕಷ್ಟ ಚತುರ್ಥಿಯ ಈ ದಿನ ನಾವು ಮುದ್ಗಲ ಮಹಾಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶ ಪಂಜರ ಮಂತ್ರ ಈ ಮಂತ್ರವು ನಮಗೆ ಧೂಮ್ರವರ್ಣ ಚರಿತೆಯ ಹದಿಮೂರನೇ ಅಧ್ಯಾಯದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಇಂದು ಈ ಮಂತ್ರವನ್ನು ತ್ರಿಕಾಲದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಚಿಂತಿಸಿದ ಫಲಗಳೆಲ್ಲ ಶೀಘ್ರದಲ್ಲಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಕವಚದ ರೀತಿ ಈ ಮಂತ್ರ ರಕ್ಷಿಸುತ್ತದೆ ಕೆಲಸದ ಮಧ್ಯದಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳು ದೂರವಾಗುತ್ತವೆ ಮರ್ತ್ಯಲೋಕದ ಅಂದರೆ ಭೂಲೋಕದ ಸರ್ವಸುಖ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಂಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ ಉರಿ ಮೂತ್ರದ ಸಮಸ್ಯೆ ನಿಮಗಿದ್ದರೆ ಈ ಒಂದು ಸರಳ ಉಪಾಯ ಮಾಡಿ ಪ್ರತಿದಿನ ಒಂದು ಲೋಟ ಅನನಾ ಹಣ್ಣಿನ ರಸಕ್ಕೆ ಒಂದು ಲೋಟ ನೀರು ಬೆರೆಸಿ ಸೇವಿಸಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಉರಿಮೂತ್ರದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तम् तम् प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तम् प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तम् तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्थम् तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्जस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यं चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तम् तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तम् तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तम् तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् यम्यम् चिन्तयते मर्त्यस्तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम्